आणि शुक्रवारच्या निमित्ताने दुर्गा स्तुतीचा पाठ अवश्य करावा चला श्रवण करूया कत्यायनी महामाये खड्गबाणधनुर्धरे खड्गधारिणीचण्डी दुर्गादेवी नमोस्तुते वसुदेवसुते काली वसुदेवसहोदरी वसुन्धराश्रिये नन्दे दुर्गादेवी देवी ते योगनिद्रे महानिद्रे योगमाये महेश्वरी योगसिद्धिकरी शुद्धे दुर्गा दुर्गादेवी नमोस्तु ते बाहवे शार्गजायतबाहवे पीताम्बरधरे धन्ये दुर्गा देवी ते रुर्यजुस्सामथर्वाणश्चतुस्सामन्तलोकिनी ब्रह्मस्वरूपिणी ब्राह्मी दुर्गादेवी नमस्तु ते ऋष्णीनां कुलसम्भूते विष्णुनाथसहोदरी ऋष्णिरुपधरे धन्ये दुर्गादेवी नमोऽस्तु ते सर्वज्ञे सर्वज्ञे सर्वे सर्वेशे सर्वसाक्षिणि सर्वामृतजटाभारे दुर्गादेवी नमोऽस्तु ते अष्टबाहुमहासत्त्वे अष्टमी नवमी प्रिये अष्टासु प्रिये भद्रे दुर्गा देवी नमोस्तुते दुर्गाष्टकमिदानपुण्यं भक्तितोयः पठे नरः सर्वकाममवाप्नोति दुर्गालोकं स गच्छति